आदित्यहृदयस्तोत्र। ॐ अस्य आदित्यहृदयस्तोत्रस्य अगस्त्यऋषिः अनुष्टुप्छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्या सिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतस्य समागम्यं द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद रामगस्त्यो भगवांस्तदा राम राम महाबाहो शृण्वयं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्वेष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहिन् प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्व सहस्रार्ची सप्तसप्तिमरीर्चिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकुसुमान् हिरण्यगर्भ शिशिरस्तपनो हस्करो रविः अग्निर्गर्भोदितेः पुत्रः शङ्खः शिशिरनाशिनः व्योमनाथस्तमोभेदी ऋग्यजुषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्मोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभु पायतेष तपत्येष वर्षतेष गभस्तिभिः एष सुप्तेषु जागृति भूतेषु परनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव
क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभु। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततोऽगस्त्यो जगांस यथागतम्। एतच्छ्रुत्वा महातेज नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परमं हर्षमवाप्तवान्। तैराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थः समुपागतम्। सर्वयत्नेन महता वृतस्तस्य वधेऽभवत्। अथ रविर्वदननिरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः। निश्चरपतिसंशयं वेदयित्वा सुरगणमध्यगतो वचस्त्वरेति।